ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणं किष्किन्धाकाण्डं द्वितीयः सर्गः। हनुमत्प्रेषणं। वचो विज्ञाय हनुमान् सुग्रीवस्य महात्मनः पर्वतादृश्यमूकात् पुप्लुवे यत्र राघवम् कपिरूपं परित्यज्य हनुमान् मारुतात्मजः भिक्षुरूपं ततो भेजे शठबुद्धितया कपिः। ततः स हनुमान् वाचा श्लक्ष्णया सुमनोज्ञया विनीतवदुपागम्य राघवौ प्रणिपत्य च आबभाषे ततौ वीरौ यतावत् प्रशशंस च सम्पूज्य विधिवद्वीरौ हनुमान् मारुतात्मजः। उवाच कामतो वाक्यं मृदुः सत्यपराक्रमौ राजर्षिदेवप्रतिमौ तापसौ संशितौ व्रतौ देशं कथमिमं प्राप्तौ भवन्तौ वरवर्णिनौ त्रासयन्तौ मृगगणान् अन्यांश्च वनचारिणः पम्पातीररुहान् वृक्षान् वीक्षमाणौ समन्ततः इमां नदीं शुभजलां शोभयन्तौ तरस्विनौ धैर्यवन्तौ सुवर्णाभौ कौयुवां क्षीरवाससौ निःश्वसन्तौ वरभुजौ पीडयन्ता विमा प्रजाः सिंहविप्रेक्षितौ वीरौ सिंहादिबलविक्रमं शक्रचापनिभे चापे गृहीत्वा शत्रुसूदनौ श्रीमन्तौ रूपसम्पन्नौ वृषभश्रेष्ठविक्रमौ हस्तिहस्तोपमभुजौ द्युतिमन्दौ नरर्षभौ प्रभया पर्वतेन्द्रोऽयं युवयोरवभासितः राज्यार्हावमरप्रज्ञौ कथं देशमिकागतौ पद्मपत्रेक्षणौ वीरौ जडामण्डलधारिणौ अन्योन्यसदृशौ वीरौ देवलोकादिवागतौ यदृच्छ एव सम्प्राप्तौ चन्द्रसूर्यौ वसुन्धरां विशालवक्षौ वीरौ मानुषौ देवरूपिणौ सिंहस्कन्दौ महोत्साहौ समदाविव गोवृषौ आयताच्च सुवृत्ताश्च बाहवः परिगोपमाः सर्वभूषणभूषार्हाः किमर्थं न विभूषिताः उभौ योग्यावहं मन्ये रक्षितुं पृथिवीमिमां ससागरवनां कृष्णां विन्ध्यमेरुविभूषिताम् इमे च धनुषी चित्रे श्लक्ष्णे चित्रानुलेपने प्रकाशे ते यदेन्द्रस्य वज्रे हेमविभूषिते सम्पूर्णा निशितैर्बाणैः तूणा च शुभदर्शनाः जीवितान्तकरैर्घोरैः श्वसद्भिरिव पन्नकैः महाप्रमाणौ विस्तीर्णौ तप्तहाटकभूषितौ खड्गावेदौ विराजेते निर्मुक्ताविव पन्नगौ एवं मां परिभाषन्तं कस्माद्वै नाभिभाषतः सुग्रीवो नाम धर्मात्मा कच्चिद्वानरयूतपः वीरो विनिकृतो भ्रात्रा जगद्भ्रमदि दुःखितः प्राप्तोऽहं प्रेषितस्तेन सुग्रीवेण महात्मना राज्ञा वानरमुख्यानां हनुमान् नाम वानरः युवाभ्यां सह धर्मात्मा सुग्रीवः सख्यमिच्छति तस्य मां सशिवं वित्तं वानरं पवनात्मजं भिक्षुरूपप्रतिच्छन्नं सुग्रीवप्रियकाम्यया ऋष्यमूकादिह प्राप्तं कामगं कामरूपिणम् एवमुक्त्वा तु हनुमान् तौ वीरौ रामलक्ष्मणौ वाग्यज्ञौ वाक्यकुशलः
पुनर्नोवाच किञ्चन एतच्छ्रुत्वा वचस्तस्य रामो लक्ष्मणमब्रवीत् प्रकृष्टवदनः श्रीमान् भ्रातरं पार्श्वतस्थितं सचिवोऽयं कबीन्द्रस्य सुग्रीवस्य महात्मनः तमेव काङ्क्षमाणस्य ममान्तिकमुपागतः अभिभाषस्व सौमित्रे सुग्रीव सचिवं कपिं वाक्यज्ञं मधुरैर्वाक्यैः स्नेहयुक्तमरिन्दम नानृग्वेदविनीतस्य नायजुर्वेदधारिणः न सामवेदविदुषः शक्यमेवं प्रभाषितुं नूनं व्याकरणं कृष्णम् अनेन बहुधा श्रुतं बहुव्याकरतानेन न किञ्चिदपशब्दितम् न मुखे नेत्रयोर्वापि ललाटे च भ्रुवोस्तथा अन्येष्वपि च गात्रेषु दोषसंविदितः क्वचित् अविस्तरम् असन्दिग्धम् अविलम्बितमद्रुतम् उरस्तं कण्टकं वाक्यं वर्तते मध्यमे स्वरे संस्कारक्रमसम्पन्नाम् अधृतामविलम्बिताम् उच्चारयति कल्याणीं वाचं हृदयहारिणीम् अनया चित्रया वाचा त्रिस्थानव्यञ्जनस्तया कस्य नाराध्यते चित्तम् उद्यतासेररेरपि एवं विदो यस्य दूतः न भवेत् पार्थिवस्य तु सिद्ध्यन्ति कथं तस्य कार्याणां गदयो नग एवं गुणगणैर्युक्ताः यस्य स्युः कार्यसाधकाः तस्य सिद्ध्यन्ति सर्वार्थाः दूतवाक्यप्रचोदिताः एवमुक्तस्तु सौमित्रिः सुग्रीव सचिवं कपिम् अभ्यभाषद वाग्यज्ञः वाग्यज्ञं पवनात्मजं विदितानौ गुणा विद्वन् सुग्रीवस्य महात्मनः तमेव चावामार्गावः सुग्रीवं प्लवगेश्वरं यथा ब्रवीषि हनुमन् सुग्रीव वचनादिग तत्तदा हि करिष्यावः वचनात् तव सत्तम तत्तस्य वाक्यं निपुणं निशम्य प्रहृष्टरूप पवनात्मजः कपिः मनः समादाय जयोपपत्तौ सख्यं तदा कर्तुमियेष ताभ्याम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे हनुमत्प्रेषणं नाम द्वितीयः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।